श्रीमात्रे नमः माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलस्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे ोन्नते कुंकुमरागशोने पुण्ड्रेक्षुपाशाङ्कुशपुष्पभानहस्ते नमस्ते जगदेकमातः माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणि पदम्बवनवासिनी जय मातङ्गतनये जय नीलोत्पलज्युते जय सङ्गीतरसिके जय लीलाशुकप्रिये जय जननी सुधा समुद्रान्तहृज्जन्मनिद्वीपसंरुढभिल्वाटवी मध्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये तृप्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावनासंभ्रमालोलनीपस्रगा बद्धूडीसनादत्रिके सानुमत्पुत्रिके शेखरीभूतशीतांशुरेखामयूकावलीबद्ध लोकसंभाविते लोकसम्भाविते कामलीनाधनुःसन्निभ्रूलता पुष्पसन्दोहसन्देहकुल्लोचने वासुदासे चने, चने चारुगोरोचना पङ्केलीललामाभिरामे सुरामे रमे चोलसत्त्वालिका मौक्तिका श्रेणिका चन्द्रिका मण्डलोद्वासि लावण्यगण्डस्तलन्यस्तकस्तूरिका पत्र रेखा समुद्भूत सौरभ्य सम्भ्रात भृङ्गाङ्गनाकीतसान्द्रीभवन्मन्त्रतन्त्रीश्वरे सुस्वरे भास्वरे वल्लकीवादनप्रक्रिया लोलतालिदलाबद्धताटङ्कभूषाविशेषान्विते सिद्धसम्मानिते दिव्यहालमदोद्वेल हेलालसचक्षुरान्दोलना श्रीसमाक्षिप्तकर्णैकनीलोत्फले पूरिताशेषलोकापि वाचाफले निर्मले श्रीफले स्वेदबिन्दुलसत्पाललावण्यनिष्यन्दसन्दोहसन्देहकृतिका मौक्तिके सर्वविश्वात्मिके कालिके मुग्धमन्दस्मितोदारवक्त्रपुरस्फुगताम्बूलकर्पूरखण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पज्युतिस्निग्धन्तावली निर्मलालोलकल्लोलसम्मेलनस्मेरशोणादरे चारुवीनादरे पक्वबिम्भादरे सुललितनवयौवनारम्भचन्द्रोदयोद्वेललावण्यदुग्दार्णवाविर्भवत्कम्बुबिम्बोकभृक्कन्दरे सत्कलामन्दिरे मन्दरे दिव्यरत्नप्रभाबन्धुरचन्नहारादिभूषा समुच्चोतमाना न वाद्यां सुशोभे शुभे रत्नकेयूररश्मिच्चटा पल्लवप्रोल्लसत्तोलताराजिते योगिविपूजिते विश्वदिन्मण्डला व्याप्तिमाणिक्यतेजस्फुरत् कङ्कणालङ्कृते विभ्रमालङ्कृते साधकै सत्कृते वासरारम्भवेला समुद्रुम्भमानारविन्दप्रतिद्वन्द्विपाणिद्वये सन्ततो अद्वये दिव्यरत्नोर्मिकादीरिति स्तोमसन्धायमानाङ्गुलीपल्लवोच्चन्नकेन्दुप्रभामण्डले सन्नताकण्डले चित्रभामण्डले प्रोलसत्कुण्डले तारकाराजिनीकाशहारावलि स्मेर चारुस्तना भोगभारालमुन्मत्य वल्लीवलिश्चेद बीजे समुल्लास सन्दर्शिताकार सौन्दर्यरत्नाकरे वल्लकीभृत्करे किङ्करश्रीकरे हेमकुम्भोपमोत्तुङ्गभक्षोजबारावनं रे त्रिलोकावनं रे लसद्वृत्तगम्भीरनाभिसरस्तीरशैवालशङ्काकरश्यामरोमावलीभूषणे मञ्जुसंभाषणे चारुषिञ्जत्कटिसूत्रनिर्भर्सितानङ्गलीलादनुशिञ्जिनिडम्बरे दिव्यरत्नाम्बरे पद्मरागोलसन्मेखलाभास्करश्रोणिशोभायितस्वर्णभूवृत्तले चन्द्रिकाशीतले

नम्रदिक्पालसीमन्तिनीकुन्तलस्निग्धनीलप्रभापुञ्जसञ्जात दूर्वाङ्कुराशिङ्क सारङ्गसंयोगरिङ्खन्नकेन्दुज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वाणेश कीनाथ दैत्येश यक्षेश वाल्पत्निकोटीरमाणिक्यसंहृष्ट बालात कोद्धामलाक्षारसारुण्य ुण्यलक्ष्मी गुरुगीताङ्गिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते तत्र विघ्नेशदुर्गावटुक्षेत्रपालैर्युते मत्तमाताङ्गकन्यासमूहान्विते मञ्जुला मेनकाधिङ्गना भिर्वेष्टिते देवि वामाधिभित् शक्तिभिस्सेविते धात्रि लक्ष्म्यादिशक्त्यष्टकै संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गना मण्डलैर्यर्चिते पञ्चबाणात्मिके पंचवान पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्तेन चानन्दिते भक्तिमाजां परं श्रेयसे कल्पसे योगिनां मानसे ज्योतसे गीत मोजसा भ्राजसे गीतविद्या विनोदादितृष्णेन कृष्णेन सम्पूजसे भक्तिमश्चेतसा वेधसा सूयसे विश्वहृत्येन वाचेन विद्याधरेर्गीयसे श्रवणहरणदक्षिण क्वानया वीनया किन्नरेर्गीयसे यक्षगन्धर्वसिद्धाङ्गनां मण्डलैर्यच्यसे सर्वसौभाग्यवाञ्चावतीर्वधूभिः सुराणां समाराध्यसे सर्वविद्यावशेषात्मकं चाटुकादासमुच्चारणं कण्ठमूलोल्लसत्वर्णं राजित्रयं कोमलश्यामलोद्धारपक्षद्वयं तुण्डशोभातिधूरीभवत् किं शुकन्तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेना क्षमालामपि ज्ञानसारात्मकं पुस्तकं चाङ्कुशम् पाशमाभिप्रति सञ्चिन्त्यसे तस्य वक््रान्तराग्यपद्यात्मिका भारती निःसरे येन वा तस्य वश्या भवन्ति स्वीयपूरुष येन वा शातकुम्भच्युतिर्भावसे सोऽपि लक्ष्मीसहस्रै परिक्रीडते किं न सिद्ध्येव पूष्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायता तस्य लीलासरोवारिदि तस्य के नन्दनं तस्य भद्रासनं भूतलं तस्य गीतेवता किङ्करी तस्य चाज्ञाकरी श्री स्वयम् सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्व सर्वतत्वात्मिके सर्व तत्वात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्व सर्वसर्वात्मिके सर्व नादात्मिके सर्व शब्दात्मिके सर्व विश्वात्मिके सर्व दीक्षात्मिके सर्व सर्वगे हे जगन्मातृके पाहिमां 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 भ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः इति श्रीमहाकविकालिदासविरचित श्रीश्यामलादण्डकं सम्पूर्ण